श्रीगुरुभ्यो नमः परमगुरुभ्यो नमः श्रीमदानन्दतीर्थभगवत्पादाचार्येभ्यो नमः हरि ओम् ॐ अञ्जनानन्दवीरं जानकीशोकनाशनं कपीशमक्षहन्तारं वन्दे लङ्काभयङ्करं यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं बाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकं मर्कटेशमहोत्साह सर्वशोकविनाशका शत्रून् संहर मां रक्ष प्रियं श्रियं दापदेहि मे श्रीरामहृदयानन्दं भक्तकल्पामहीरुहम् अभयं वरदं दोर्भ्यां कलये मारुतात्मजम् आञ्जनेयं वायुसूनं रामकार्यधुरन्धरं लङ्घिताब्धिं राक्षसान्तं प्रणमामि निरन्तरं गोष्पदीकृतवाराशिं मशकीकृतराक्षसां रामायणमहामालां रत्तं वन्दे नीलात्मजम् उल्लङ्घ्य सिन्धो सलिलं सलीलं यः शोकवह्निजनकात्मजायाः आदाय तेनैव ददाह लङ्कां नमामि तं प्राञ्जलिराञ्जनेयम् अञ्जनेयमतिपाटलाननं काञ्चनाद्रिकमनीयविग्रहं पारिजाततरमूलवासिनं भावयामि पवमाननन्दनम् अपि त्रिलोक्यभैरुल्लसन्ति तमोहरन्ति महुरान्तरं च तिष्यदृशन्नो द्विषदां जयन्तीं मध्वस्य कीर्तिर्दिननाथदीप्तिं हरि ओम् श्रीकृष्णार्पणमस्तु।